कथमस्ति? अहं सम्यक् अस्मि। भवान् कथमस्ति? आम्, सर्वं कुशलम्। संस्कृतस्य विषये सर्वत्र बहु चर्चा श्रुतवान् अहम्। संस्कृतं कुत्र कुत्र द्रष्टुं शक्यते? संस्कृतं तु अत्र तत्र नास्ति, सर्वत्र एव अधुना संस्कृतस्य चर्चा श्रूयते। उपहारगृह, रेलयानं, बस्यानं, कार्यालयं, पाठशालायाम् आदि सर्वत्र स्थाने संस्कृत एव वदन्ति जनाः। आम्। आगच्छतु मया सह, अहं दृश्यावः बस् स्थानकम्। आम् आम्, सम्यक्, चलतु। चलतु। चोरः चोरः, मम सूतः मम सूतः, पश्यतु जनः पश्यतु जनः, चोरः चोरः, मम सूतः। न न, एषः मम सूतः, न न, एषः मम सूतः, मम सूतः। न